ओं श्रौत्रार्हन्ति चणैर्गुण्यैर्महर्षिभिर्हरिवन्तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथितास्तुर्यपञ्चमाध्यायवर्तिनः प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र पूर्वकृदन्तप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र 19 पाठः गतपाठः प्रवृत्तः। अस्मिन् पाठे सर्वादौ अस्माभिः सप्तम्यां जनेर्डः इति सूत्रं पठितं। तत्र सप्तम्यन्ते उपपदे जनधातोः डप् प्रत्ययः भवति भूते इति सूत्रस्य अर्थः दृष्टः। सरसिजम् इति उदाहरणं तत्र साधितं। ततः मन्दुरायां जातः मन्दुरजः इति उदाहरणान्तरमपि दृष्टम्। अत्र मन्दुरा इत्यस्य ह्रस्वः ज्ञापोः संज्ञाच्छन्दसोर्बहुलम् इत्यनेन भवति इति तत्र स्मारितं ग्रन्थकारेण। ततः पञ्चम्याम जातौ इति सूत्रं पठितं। पञ्चम्यन्ते उपपदे अजातिवाचके जनधातोः डप् प्रत्ययः भवति। सूत्रस्य अर्थः दृष्टः। संस्कारजः अदृष्टः इति उदाहरणद्वयं दृष्टं। तदनन्तरम् उपसर्गे च संज्ञायाम् इति अग्रिमं सूत्रं दृष्टं। तत्र प्रजा इति उदाहरणं साधितं। नाम उपसर्गे पूर्वपदे अथवा उपसर्गरूपे उपपदे सति संज्ञायां गम्यमानायां जनधातोः डप् प्रत्ययः भवति इत्युक्तं। ततः अनौ कर्मणि इति अग्रिमं सूत्रं पठितम्। तत्र कर्मण्युपपदे अनु एतस्मात् परतः जनधातोः डप् प्रत्ययः भवति अनुजा पुमनुजा इति उदाहरणं तत्र साधितम्। अनुपूर्वात् जनेः कर्मण्युपपदे डस् स्यात् इति अर्थः मूले एव उक्तः। पुमांसम् अनुरुध्य जाता, तस्मात् पुमांसः पुमः पश्चात् जाता इति या सा पुमनुजा भवति इति तत्र अर्थविशेषः दृष्टः। ततः अन्येष्वपि दृश्यते इति सूत्रमस्माभिः पठितम्। अन्येषु अपि उपसर्गेषु जनेर्डः स्यात् इति अर्थः पठितः। अजः, द्विजः, ब्राह्मणजः इत्यादीनि उदाहरणानि तत्र साधितानि। तत्र उक्तम् अपि शब्दः, नाम अन्येष्वपि दृश्यते इत्यत्र अपि शब्दः सर्वोपाधिव्यभिचारार्थः तेन धात्वन्तरादपि कारकान्तरेष्वपि क्वचित् परितः खाता परिखा इति उदाहरणं तत्र साधितम्। ततः क्तक्तवतू निष्ठा इति सूत्रमग्रिमं पठितमस्माभिः। एतौ निष्ठा संज्ञौ स्तः इति सूत्रस्य अर्थः दृष्टः। ततः निष्ठा इति सूत्रं पठितं। भूतार्थवृत्तेर्धातोः निष्ठा संज्ञकः प्रत्ययः स्यात् इति सूत्रस्य अर्थः दृष्टः। ततः तत्र क्तप्रत्ययः अत्र यः, नाम निष्ठा संज्ञकयोः क्तप्रत्ययः यः भवति तस्य अर्थः स्मारितः। नाम भावकर्मणोरेव अयं भवति इति तत्र स्मारितम्। अयं क्तप्रत्ययः भवति इति। क्तवतु इति तु कर्तरि भवति इति चापि तत्र स्मारितम्। ततः तत्र स्नातं मया स्तुतस्त्वया विष्णुः विष्णुर्विश्वं कृतवान् इत्यादीनि उदाहरणानि क्रमशः तत्र अस्माभिः दृष्टानि। तदनन्तरं निष्ठायामण्यदर्थे इति सूत्रं पठितं। ण्यदर्थः भावकर्मणि। ततः अन्यत्र निष्ठायां क्षियो दीर्घः स्यात् इति पठितं। ततः क्षियो दीर्घात् इति आष्टमिकं सूत्रं पठितं। दीर्घात् क्षियः निष्ठा तस्य नः स्यात् क्षीणवान् इति उदाहरणं तत्र साधितं। भावकर्मणोऽस्तु क्षितः कामः मया इति अग्रे, नाम तत्र प्रकृते दीर्घः न भवति, णत्वमपि न भवति इत्युक्तं। ततः पूर्वं पठितं शुकः किति सूत्रं स्मारितं।
इणनिषेधविधायकं शितः शितवान् इत्यादिषु भूतवान् क्षुतः इत्यादिषु तत्र क्षुतः नुतः वृतः इत्यादिषु तत्र णत्वं न भवति इत्युक्तं क्षन्तव्यः इडागमः न भवति इत्युक्तं शुकः किति इत्यनेन। तर्हि ऊर्णूय इति धातोः विशेषः तत्र उक्तः, नाम तस्य शुकः किति इति तु एकाच् स्वेव प्रवृत्तिमर्हति। अयं तु ऊर्णूय इति धातुः सेट् सन् अनेकाच् खलु वर्तते, अतः अत्र इडागमः स्यादेव खलु इति चेत् ऊर्णोतेर्नुवद्भावः वाच्यः। नुवद्भावे कृते सति तु एकाच्त्वमपि नाम नु धातोः एकाच्त्वधर्मः अपि अत्र अतिदिष्टः इति कृत्वा एकाच्त्वात् प्रकृते अतिदेशः क्षन्तव्यः। तत्र नुवद्भावे सति शुकः किति इत्यनेन तत्र इण्निषेधः सम्पन्न एव इति तत्र पठितम्। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थमासन्। क्षियो दीर्घात् दीर्घादिति क्षियो विशेषणं तदाह दीर्घात् क्षिय इति दीर्घान्तादित्यर्थः निष्ठा तस्य न इति रदाभ्याम् इत्यतस्तदनुवृत्तेरितिभावः क्षीणवानिति क्षिधातोः कर्तरिक्तवतुः निष्ठायामण्यदर्थेति दीर्घः तकारस्य नत्वं शात् परत्वान्नः क्षितः कामः मया इति क्षपितः इत्यर्थः क्षिक्षये इत्यस्मात् अन्तर्भाविनर्थात् कर्मणिक्तः भावे तु क्षितं कामेन इत्युदाहार्यम् अत्र ण्यदर्थयोर्भावकर्मणोर्विहिते क्ते दीर्घो न भवति अण्यदर्थे इत्युक्तेः दीर्घान्तत्वाभावात् क्षियो दीर्घातिथि नत्वन्न शुकः किरीति शितित्यादौ इण्निषेधस्मारकमिदं क्षुत इति टुक्षुशब्दे अस्मात् कः ननु ऊर्णुत इति कथम् अनेकाच्कत्वेन शुक इति निषेधस्य अप्रवृत्तेरित्यतः ऊर्णोतेर्नुवदिति वार्तिकमिदम् इति तत्र एतावत्पर्यन्तः व्याख्याभागः च अस्माभिः गते पाठे पठितः। अयम् अस्मत्क्रमे 19 पाठः पूर्वकृदन्तप्रकरणस्य अस्य प्रवृत्तः अभूत्। अधुना तावत् अस्य पूर्वकृदन्तप्रकरणस्य 20 पाठः अस्माकं क्रमे अग्रे आरब्धः भवति। व्याख्याता सूत्रं प्रति इङ्गितं करोति रदाभ्याम् इत्युक्त्वा। मूले यदि पश्यामः तर्हि आष्टमिकं सूत्रं दृश्यते रदाभ्यां निष्ठातो नः पूर्वस्य चदः इति। तत्र सूत्रस्य पदपरिचयं प्राप्नुमः, ततः सूत्रार्थं द्रक्ष्यामः। तत्र रदाभ्याम् इति पञ्चम्यन्तं भवति, पञ्चमी विभक्तेः एकवचनान्तं भवति, क्षन्तव्यः द्विवचनान्तं भवति। निष्ठातः इति अव्ययं भवति, तस् प्रत्ययान्तम् अव्ययं भवति। नः इति प्रथमान्तं भवति, अकारः अत्र उच्चारणार्थकः भवति। पूर्वस्य इति षष्ठ्यन्तं च इति अव्ययं दः इत्यपि नः इति तु प्रथमान्तं, नः इति प्रथमान्तं विधीयमानं, पूर्वस्य षष्ठ्यन्तं च इति अव्ययं दः इति तत्र षष्ठ्यन्तं पदं भवति। सम्यक्। तत्र व्याख्याता कथयति निष्ठायाः नैव ततः पूर्वं कथयति रदाभ्याम् इत्यत्र रदाभ्याम् इत्यकारावुच्चारणार्थौ, अत्र अकारौ यौ पठितौ वर्तेते तौ उच्चारणार्थौ स्तः खलु। नाम तत्र रेफः दकारश्च विवक्षितः वर्तते। कथयति तदाह रेफदकाराभ्याम् इति मूले उक्तं खलु, रेफदकाराभ्यां परस्य निष्ठा तस्य नः स्यात् इति। एवं खलु।
निष्ठातः इति मया अव्ययम् उक्तं खलु, भ्रमवशात् उक्तं, मम दोषः सः, तथा नास्ति। व्याख्यातारं पश्यन्तु। निष्ठायाः तु निष्ठात् षष्ठी तत्पुरुषः भवति। नाम निष्ठा या वर्तते तस्याः यः तकारः सः, एवं खलु, तस्य निष्ठात इति विग्रहः, तदाह निष्ठा तस्येति इति मूले उक्तं खलु। निष्ठा तस्य नाम निष्ठायाः यः तकारः तस्य नः स्यात्। व्याख्याता कहते निष्ठा तकारस्य इत्यर्थः, नः स्यात्, नकारः स्यात् इत्यर्थः। सूत्रे न इति प्रथमान्त अकारः उच्चारणार्थः तत्पूर्वमेव उक्तं। दकारस्य चेति, एवं खलु, दकारस्य च, तत्र मूले उक्तं खलु किं, रेफदकाराभ्यां परस्य निष्ठा तस्य नः स्यात् निष्ठापेक्षया पूर्वस्य धातोर्दकारस्य च। नाम निष्ठापेक्षया, निष्ठातः पूर्वः यदि, निष्ठापेक्षया पूर्वस्य यदि धातोः दकारः वर्तते तस्यापि नत्वं भवति इति भावः, एवं खलु। व्याख्यातः दकारस्य चेति नकारः इत्यनुषज्यते च ग्रहणसामर्थ्यात्। सूत्रे द इति षष्ठ्यन्तमिति भावः। चरितम् उदितम् इत्यत्र तु नत्वं न, एवं खलु। कुतः कथ्यते? निष्ठातकारस्य इटाव्यवहितत्वेन हृदाभ्यां परत्वाभावात्, एवं खलु। रेफात् परस्योदाहरति, एवं खलु। यथा सूत्रार्थः दृष्टः, रेफदकाराभ्यां परतः निष्ठा तस्य नः स्यात्। किमुदाहरति? श्रृ कथयति, श्रृ इति श्रृ धातोः क्तप्रत्ययसूचनमिदं श्रुहिंसायाम् इति धातुः पठितः खलु अस्माभिः। तत्सम्बद्धम् उदाहरणमत्र कथयामः इति सूचनाय अयम् अविभक्तिकः निर्देशः कृतः वर्तते इति भावः। समीचीनम्। क्तप्रत्ययः भवति केन? निष्ठा इत्यनेन, एवं खलु। व्याख्याता वदति ननु, अस्तु अग्रे भिन्नः विचारः। मूले पश्यन्तु, श्रृ ऋत इत् रपरः, नाम ऋत इद्धातोः इत्यनेन इत्त्वं भवति। रपरः उरुण्डपरः इत्यनेन रपरत्वं भवति। अग्रे कथयति णत्वं शीर्णः इति च भवति, एवं खलु। अतः शीर्ता एवं, परन्तु अत्र रोरुपधाया दीर्घ इकः इत्यनेन हलिच इत्यनेन दीर्घः भवति। तत्र रोरुपधाया इति विषयः अपि तत्र अनुवर्तते, तेन दीर्घः भवति। शीर् न णत्वं केन? अट्कुवाङ् व्यवाये शीर्ण नैव रदाभ्यां क्षन्तव्यः, किं तद्? रसाभ्यां णोनः समानपदे इत्यनेन णत्वं। यतः शीर्न रेफात् अव्यवहितः परतः नकारः अस्ति इति कृत्वा। समीचीनम्। अग्रे व्याख्याता कथयति ननु कृतस्य अपत्यं कार्तिः कथं सिद्ध्यति? कथयति अग्रे अत इय आदिवृद्धिः तद्धिते पठितं खलु। रपरत्वं ऋस्थानस्य ऋ शब्दस्य ऋ वर्णस्य स्थाने आ इति वृद्धिः भवति, रपरत्वं च तत्र भवति इति भावः, एवं खलु। अग्रे कथयति अत्र निष्ठातकारस्य रेफात् परस्य क्व कृतस्य अपत्यं कार्तिः, एवं खलु। यतः कार्तिः इदानीम् अत्र आदिवृद्धिं कृत्वा रेफात् परतः यः तकारः लभ्यमानः वर्तते सः निष्ठात् तकारभूतः वर्तते खलु। कथयति रेफात् परस्य नत्वं स्यात् इति आह, तस्यापि नत्वं स्यात्। कार्तिः इति न स्यात्, कार्निः पुनः नत्वं इति कारणिः इति स्यात्, परन्तु अपेक्षितं तु कार्तिः इत्येव। इत्यतः आह बहिरङ्गत्वेन इति मूले पश्यन्तु।
बहिरङ्गत्वेन वृद्धेः असिद्धत्वात् न इह कृतस्य अपत्यं कार्तिः न इह नाम क्व कृतस्य अपत्यं कार्तिः इति। एवं खलु नाम प्रकृते आदिवृद्धिः या वर्तते सा बहिरङ्गत्वं भजते न त्वापेक्षया। तर्हि अन्तरङ्गे कार्ये कर्तव्ये बहिरङ्गस्य असिद्धत्वं भवति। असिद्धत्वात् यदि वृद्धिरेव नास्ति न त्वदृष्टौ तर्हि रेफोऽपि नायाति। रेफः यदि नायाति तर्हि हृदाभ्यां निष्ठातः पूर्वस्य जदः इत्यस्य सूत्रस्य वृद्धिरपि न भवति। अतः एवं युक्त्या नाम शास्त्रयुक्त्या प्रकृते णत्वं वार्यते कार्तिः इत्येव भवति इति भावः। सम्यक्। यदि रेफात् परतः यावन्ति उदाहरणानि सम्भवन्ति यावन्तः विचाराः सम्भवन्ति ते विचाराः कृताः, उदाहरणानि च प्रस्तुतानि। अधुना अग्रे अत्र कथयति व्याख्याता दात्परस्य उदाहरति। रेफात् परस्य उदाहृतं खलु पूर्वम्, इदानीं दात्परस्य नाम दकारात् परतः विद्यमानस्य उदाहरणम् अधुना प्रस्तूयमानमस्ति इत्यर्थः। छिन्नो भिन्न इति मूले अस्ति खलु, छिन्नः भिन्नः। छिद्र भिद्र इति धातुद्वयं छिद् भिद् क्ता एतस्य त अवशिष्यते। अग्रे कथयति अत्र निष्ठातकारस्य धात्वन्तदकारस्य च नत्वम् इति भावः। उक्तं खलु पूर्वस्य चदः नाम निष्ठापेक्षया पूर्वस्य धातोः दकारस्य च नत्वं भवति इति भावः। अतः छिन्न न भिन्न न मेलनेन छिन्नः भिन्नः इति रूपं सिद्धं भवति इति। हृदाभ्यां निष्ठातो नः पूर्वस्य चदः इति सूत्रगतः विशेषः। क्तप्रत्ययस्य प्रकृतिसम्बन्धः भवति इति कृत्वा क्तप्रत्ययसम्बद्धा नत्वव्यवस्था उच्यमाना वर्तते। तादृशी एव व्यवस्था इदानीम् अग्रे इतोपि उच्यमाना वर्तते। तदर्थं सूत्रं पश्यामः। तत्र आम् व्याख्याता इङ्गितं करोति संयोगादेः। मूले पश्यामश्चेत् सूत्रं भवति तत्र संयोगादेरातो धातोर्यण्वतः इति भवति सूत्रम्। सूत्रस्य पदपरिचयः एकवारं कर्तव्यः। संयोगादेः इति तत्र षष्ठ्यन्तं षष्ठीविभक्तेः एकवचनान्तं भवति। संयोगः आदिः यस्य सः संयोगादिः तस्य संयोगादेः एवं विग्रहः। धातोः इत्यपि षष्ठ्यन्तं संयोगादेः इति धातोः विशेषणं भवति। यण्वतः यण् अस्मिन्नस्ति इति यण्वान् तस्य यण्वतः। सूत्रे संयोगादेः पुनः आतः इत्यपि अस्ति खलु। आतः इति चेत् इदमपि षष्ठ्यन्तं भवति। नाम धातोः एव सर्वाणि पदानि इमानि विशेषणानि वर्तन्ते। धातोः इति विशेष्यं चेत् संयोगादेः आतः यण्वतः यण्वान् सः धातुः अपेक्षितः, अपि च संयोगादिः अपेक्षितः, अपि च आकारान्तः अपेक्षितः। सम्यक्। तत्र हृदाभ्यां निष्ठातो नः पूर्वस्य जदः इत्यतः निष्ठातः नाम निष्ठातकारस्य इत्यनुवर्तते। नः इति च अनुवर्तते। व्याख्याता कथयति निष्ठातस्य न स्यादिति शेषपूर्णमिदं मूले पश्यन्तु। निष्ठातस्य न स्यात् नाम संयोगादिः यः धातुः आकारान्तः च यः धातुः यण्वान् अपि सः भवेत्। नाम संयोगादिः आकारान्तः यण्वांश्चापि सः भवेत्। तादृशात् धातोः परतः निष्ठातकारस्य नः स्यात् इति भावः। सम्यक्। उदाह्रियते द्राणः। एवं खलु कथयति द्राण इति द्राकुत्सायां गतौ अस्मात् कृतः नत्वं तर्हि पश्यन्तु द्रा धातु आकारान्तः अस्ति। संयोगादिः वर्तते आकारान्तः न क्षन्तव्यः। संयोगादिः वर्तते आकारान्तः वर्तते यण्वान् च अस्ति। अस्मिन् रेफोऽपि अस्ति। रेफः यण् भवति। समीचीनम्। अतः द्राणः इति
प्रयोगः अत्र सिद्धः भवति नाम अणत्वं भवति पश्चात् रसाभ्यां णोनः समानपदे इत्यनेन अणत्वे सति द्राण इति रूपं सिद्धं भवति दृ आन न अत्र तु रसाभ्याम् इति न अट्कुपाङ्गं यतः आकारेण व्यवधानमस्ति खलु इति कृत्वा अग्रे ग्लान इति एवं खलु तत्र ग्लै व्याख्याता कथयन्नस्ति ततः पूर्वं परन्तु मूले अन्यदपि उदाहरणमस्ति खलु तद्विषये व्याख्यात्रा नोक्तं किं स्त्यानः इति प्रकृते कः धातुः भवति इति चेत् स्त्यै इति धातुः पठितः खलु अस्माभिः किमर्थकः शब्दसङ्घातयोः भौवादिकः सः धातुः अनिट् परस्मैपदी च स्त्यै क्ता आदेच उपदेशेषिति एवं खलु आत्वं भवेत् खलु स्त्या त ततः धातुः संयोगादिः अस्ति आकारान्तः अस्ति यण्वाञ्चास्ति अतः निष्ठा तकारस्य नत्वं स्त्यान विभक्तिकार्ये कृते स्त्यानः इति सिद्ध्यति इदानीम् अग्रिमम् उदाहरणं कथयति व्याख्याता ग्लान इति मूले अस्ति खलु ग्लानः कथयति ग्लै हर्षक्षये आदेच उपदेशे आत्वे नत्वं किमपि नास्ति स्त्यानः इति यथा तद्वद् ग्लानः इत्यपि सिद्ध्यति समीचीनम् इति एतत् सूत्रगतः कश्चन विशेषः भवति इदानीम् अग्रे नत्वप्रकरणस्थमेव साक्षात् अव्यवहितम् अग्रिमं सूत्रम् अष्टाध्यायीस्थम् उच्यमानं वर्तते मूले व्याख्यायां च दृश्यते ल्वादिभ्यः इति समीचीनं तत्र ल्वादिभ्यः पञ्चमी विभक्तेः एकवचनान्तम् इदं पदं भवति तत्र लूञ्छेदने क्रियादिगणे धातुः भवति लू आदौ येषां ते ल्वादयः तेभ्यः ल्वादिभ्यः सम्यक् तत्र व्याख्याता कथयति एकविंशतेरिति एवं खलु मूले उक्तं खलु किम् एकविंशतेर्लूयादिभ्यः प्राग्वत् नाम लूयादिभ्यः परतः निष्ठातकारस्य नत्वं भवति इति भावः समीचीनम् इति सूत्रस्य अर्थः तर्हि क्रियादिगणं यदि वयं पश्यामः तत्र लू धातोः आरभ्य अग्रे एकविंशतिः ये धातवः वर्तन्ते ते अत्र अवगन्तव्याः तदेव व्याख्याता कथयन्नस्ति क्रियादिषु क्रियादिषु 22 तेषु आद्यं पूयं विहाय ल्वादिभ्यः एकविंशतेरित्यर्थः इति कथयन्नस्ति एवं खलु तत्र एतेषां ग्रहणमत्र कर्तव्यम् आद्यं पूयं विहाय ल्वादिभ्यः इति एकविंशतेरित्यर्थः क्रियादिषु प्वादयः 22 वर्तते नाम लूय एतस्मादपि पूर्वं पूञधातुः अस्ति तं विहाय अन्ये ये एकविंशतयः ते ल्वादयः भवन्ति ते पठिताः सन्ति अस्माभिः अस्तु उदाह्रियते मूले लूनः लूयधातोः क्तप्रत्ययः भावकर्मणोः प्रकृते तु इदं भावे कर्मणि स्यात् कर्मणि यतः धातुः अयं सकर्मकः खलु लूयच्छेदने अतः
तर्हि निष्ठातकारस्य नत्वं भवति लूनः इति भवति, लूतः इति न भवति, एवं खलु। ज्या, तेषु ज्या इत्यपि धातुः अस्ति। व्याख्यातगते धातुसूचनं, ग्रहिज्येति सम्प्रसारणसूचनं, मूले अस्ति खलु ग्रहिज्या। तर्हि ज्या त इति स्थिते व्याख्यातगते ज्या त इति स्थिते संयोगादेः इति निष्ठा नत्वस्य असिद्धत्वात्, एवं खलु। ततः प्रागेव सम्प्रसारणे पूर्वरूपे च, एवं खलु। धातुः कः अस्ति अत्र? ज्या इत्येव खलु। किं कथेन अस्ति व्याख्याता? ज्यात इति स्थिते संयोगादेः इति निष्ठानत्वस्य असिद्धत्वात्, संयोगादेर्धातुर्निण्वतः इति एतेन नत्वं क्रियते, तस्य असिद्धत्वात्, निष्ठानत्वस्य असिद्धत्वात्, ततः प्रागेव सम्प्रसारणे, असिद्धत्वात् सम्प्रसारणं भवति। जि आ त पूर्वरूपे च जि, एवं खलु। त नाम अस्मद्दृष्टौ तु नत्वं जातमस्ति, जि न कथयति कृते आतः परत्वाभावात् संयोगादेः इति नत्वस्य अप्राप्तौ अनेन नत्वम्, ओहो केन? ल्वादिभ्यश्च। तत्र प्रकृते पूर्वमेव णत्वं कर्तुं न शक्यते, यतः तस्य तु असिद्धत्वात् निवृत्तिः जायते खलु। अतः असिद्धत्वात् संयोगादेः इत्यतः पूर्वमेव सम्प्रसारणं पूर्वरूपं भवति इति भावः। वा न वा? परन्तु तत्र सम्प्रसारणम् इ इति जातम्, आ इति अवशिष्यते, पूर्वरूपे सति जि न इति स्यात् खलु। तर्हि तत्र दीर्घः केन इति चेत् हलः इति सूत्रं पठितमस्ति अस्माभिः, तेन दीर्घो भवति। अतः जीन, ल्वादिभ्यश्च इत्यनेन नत्वं जीन विभक्तिकार्ये कृते जीनः इति प्रयोगः तत्र सिद्धो भवति। समीचीनं। ततः अग्रे किं कथयन् अस्ति पश्यामः। वार्तिकम् अस्ति, व्याख्याता कथयति दुग्वोर्दीर्घश्च, मूले द्रष्टव्यं। मूले उक्तवान् खलु दुग्वोर्दीर्घश्च, व्याख्याता स्पष्टप्रतिपत्त्यर्थं च कथयति वार्तिकमिदं। दुग्वोः इति षष्ठ्यन्तं पदं समाहारद्वन्द्वः भवति, दुश्च गुश्च दुगु तयोः दुग्वोः, एवं खलु। दीर्घः इति प्रथमान्तं च इति च अव्ययं भवति। किमुच्यते? दु गु आभ्यां परस्य निष्ठा तस्य नत्वं प्रकृतेर्दीर्घश्च इत्यर्थः। तर्हि किम् उदाह्रियते? दुगतौ, दूनः, टुदु उपतापे इत्ययं तु न गृह्यते सानुबन्धकत्वात्, एवं खलु। तत्र व्याख्याता कथयिष्यति अग्रे। ततः पूर्वं व्याख्याता किं कथयन् अस्ति पश्यामः। मृदुतया दुतया इति माघकाव्ये दुतशब्दं साधयितुमाह टुदु उपतापे इति, मूले अस्ति खलु। किं टुदु उपतापे इत्ययं तु न गृह्यते सानुबन्धकत्वात्, एवं खलु। नाम निरनुबन्धकसानुबन्धकग्रहणे निरनुबन्धकस्य एव ग्रहणं भवति इति खलु। इति अस्माभिः पूर्वं क्वचित् पठितं श्रुतं खलु। निरनुबन्धकग्रहणे न सानुबन्धकस्य ग्रहणं, परन्तु निरनुबन्धकस्य एव ग्रहणं भवति इति भावः। तर्हि प्रकृते दुग्वोः, प्रकृते दुगु इति एतौ द्वौ निरनुबन्धकभूतौ एव ग्राह्यौ इति भावः।
एवं खलु। तत्र वस्तुतः गु इति यः धातुः वर्तते, गु पुरीषोत्सर्गे इति निरनुबन्धकोऽपि अस्ति सानुबन्धकोऽपि अस्ति, परन्तु प्रकृते दु इति तु निरनुबन्धकः एव खलु गृहीतः, अतः निरनुबन्धकग्रहणे सानुबन्धकस्य ग्रहणं न भविष्यति इति भावः। तदेव कथति टुदु उपतापेत्येन तु न गृह्यते सानुबन्धकत्वात्, नाम टुदु उपतापेति सानुबन्धकत्वं भजते इति भावः। सम्यक्। अग्रे कथयति तत्र मृदुतया दुतया इति माघः, अत्र क्तान्तं वर्तते। मृदुतया दुतया, दुता इति अस्ति तत्र शब्दः, दुत इति अस्ति, तस्मात् प्रायः टापि सति मृदुता दुता इति साधितं वर्तते। मृदुतया दुतया इत्यत्र दुता इति, मृदुता इति भिन्नं, दुता इत्यत्र विचारः क्रियमाणः वर्तते, यस्य तृतीयान्तमिदं वर्तते। सम्यक्। यस्तु निरनुबन्धकः तस्य तु दूनः, तत्र तु नत्वं दीर्घश्च भविष्यत्येव इति भावः। एवं खलु। ततः अग्रे गूणः व्याख्यातः गुधातोः क्ते दीर्घः, एवं खलु। गु पुरीषोत्सर्गे तौदादिकः धातुः, एवं खलु। अकर्मकः वस्तुतः भौवादिकश्चेत् सकर्मकोऽपि नैव, अकर्मक एव। तथा चेत् भावे न स्यात् खलु, क्षन्तव्यः, कर्मणि न स्यात् खलु, भावे एव स्यात्। भावे चेत् नपुंसकत्वं स्यात्, गूणम् इति वक्तव्यम्। गूणः इति पुंसि यत् साध्यते तत्तु द्रष्टव्यम्। अस्तु, अग्रे पुनः अत्र वार्तिकं पूञो विनाशे व्याख्यातः कथति वार्तिकमिदम् इति। विनाशार्थात् पूञः परस्य निष्ठा तस्य नत्वमित्यर्थः। पूना यवाः विनष्टाः इत्यर्थः, एवं खलु। कर्मणि प्रत्ययः एषः। पूतमन्यत्, तत्र विनाशार्थः नास्ति, अतः तत्र तकारस्य नत्वं न भवति, तत्र पूतम् इत्येव भवति इति भावः। इति अयम् अर्थः अस्य अयं विशेषः अस्मिन् वार्तिके भवति। अग्रे वार्तिकान्तरमत्र वर्तते। व्याख्यातः कथयति सिनोतेरिति, मूले पश्यामश्चेत् सिनोतेर्ग्रासकर्मकर्तृकस्य इत्यस्ति, एवं खलु। सिनोतेः षष्ठ्यन्तम्, एवं खलु। ततः ग्रासकर्मकर्तृकस्य इत्यपि षष्ठ्यन्तम्। व्याख्यातः कथयति वार्तिकमिदं कर्मैव कर्ता कर्मकर्ता, कर्मकर्तृप्रकरणं पूर्वं पठितम् अस्माभिः। ग्रासः कर्मकर्ता यस्य सः ग्रासकर्मकर्तृकः, तस्मात् शीयबन्धने इत्यस्मात् परस्य निष्ठा तस्य नत्वम् इत्यर्थः। तादृशात् शीयबन्धने धातोः कीदृशात्, यस्य ग्रासः कर्ता भवति नत्वमित्यर्थः। किमुदाह्रियते? सिनोग्रासः, ग्रास अस्तु, सिनोग्रासः इति वा न वा? तर्हि प्रकृते शीयधातोः यः क्तप्रत्ययः विहितः, तस्य क्तप्रत्ययस्य सकारस्य नत्वं भवति। क्तप्रत्ययस्तु निष्ठा इत्यनेन, शीय धातुः शोपदेशः, अतः धात्वादेशः सः इत्यनेन षकारस्य सत्वमपि अत्र भवति इत्यपि द्रष्टव्यम्। समीचीनम्। तर्हि सिनोग्रासः स्वयमेव एवं रीत्या कर्मकर्तृभूतः अत्र ग्रासः भवति इति भावः। अग्रे ग्रास किं
ग्रास इति किं सितापाशेन सूकरी एवं खलु। अत्र कर्मकर्तृत्वं नास्ति। यतः सूकरी प्रकृते कर्म वर्तते, तस्यां कर्तृत्वविवक्षा नास्ति। सा पाशेन सिता अर्थात् बद्धा वर्तते। सिनोग्रासः इत्यत्र तु स्वयमेव इत्यध्याह हृत्य सिनोग्रासः स्वयमेव ग्रासस्य कर्मकर्तृत्वम् अत्र अवगन्तव्यम्। अतिशय सौकर्यातिशये गम्यमाने अथवा सौकर्यातिशयविवक्षायां कर्मणः कर्तृत्वेन विवक्षा क्रियते इति पूर्वं पठितं खलु कर्मकर्तृप्रकरणे। तत्र इदमपि वार्तिकम् अस्माभिः स्मृतमासीत्, भवन्तः स्मरेयुः क्वचित् प्रकरणे मध्ये प्रयोजनवशात्। अतः अत्रत्यस्य विषयस्य अवगमनाय क्लेशः एव नास्ति। परन्तु किं कथयति, ग्रास इति किं सिता पाशेन सूकरी, नाम प्रकृते ग्रासः नास्ति, सूकरी वर्तते ग्रासस्थाने। अतः प्रकृते न तुन्न भवति। सूकर्याः यदि कर्मकर्तृत्वं विवक्ष्यते चेदपि सिनासूकरी इति वक्तुं न शक्यते। अतः ग्रासकर्मकर्तृकस्य एव इत्युक्तम्। एवं खलु। इदानीम् अग्रे उच्यते किं कर्मकर्तृकस्य इति किं सितो ग्रासः देवदत्तेन। अत्र ग्रासः यः वर्तते सः कर्मभूतः वर्तते, कर्मकर्तृभूतः नास्ति इति कारणादेव प्रकृते नत्वं न भवति। यत्र कर्मकर्तृभूतः ग्रासः तत्रैव तादृशकर्मकर्तृकस्य एव सिधातोः परतः तस्य नत्वं भवति, सिनः ग्रासः इति भावः। एवञ्च कर्मकर्तृप्रकरणस्था व्यवस्था अपि एतेन व्याजेन प्रकृते अस्माकं स्मृता अभूत्। एवं खलु। इति अयं विशेषः अस्मिन् वार्तिके भवति। इदानीं वयम् अग्रिमं वार्तिकं क्षन्तव्यः, अग्रिमं सूत्रम् अत्र पठामः। रदाभ्यां निष्ठातो पूर्वस्य क्षन्तव्यः संयोगादेरातो धातोर्यण्वतः इति सूत्रसमनन्तरं लवादिभ्यः इति पठितं। तद् लवादिभ्यः इति सूत्रसमनन्तरमेव सूत्रमग्रे पठ्यमानं वर्तते। मूले अस्ति, व्याख्यायां च अस्ति, ओदितश्च इत्यस्ति। तत्र ओदितः षष्ठ्यन्तं भवति पदं, षष्ठीविभक्तेः एकवचनान्तं। क्षन्तव्यं पञ्चम्यन्तं च इति अव्ययपदं। वस्तुतः तथा चेत् तत्रापि पञ्चम्यन्तानि एव पदानि ग्राह्यानि वा इति। संयोगादेरातो धातुर्यण्वतः, संयोगादेः आदन्तात् धातोः यण्वतः परतः विद्यमानस्य तस्य नः स्यात्। पञ्चम्यन्ते स्वीकार्यपि क्लेशो नास्ति। अस्तु। वस्तु पञ्चम्यन्तमेव ग्राह्यम्। ओदितः इति पञ्चम्यन्तं, च इति अव्ययम्। ओत् इत् यस्य सः ओदित् बहुव्रीहिः भवति, तस्मात् ओदितः। समीचीनम्। अग्रे कथयति ओकारेतः धातु व्याख्याता कथयन् अस्ति। यतः अत्र रदाभ्यां निष्ठातो नः पूर्वस्य जतः इत्यतः निष्ठातः इत्यनुवर्तते, नः इति च अनुवर्तते। अतः सूत्रार्थः द्रष्टव्यः। मूले नास्ति, सूत्रार्थः स्पष्ट एव इति कृत्वा नोक्तः, व्याख्यात्रा उच्यमानः अस्ति। ओकारेतो धातोः परस्य निष्ठा तस्य नत्वमित्यर्थः। एवं खलु। उदाह्रियते भुग्नः, भुजो भुग्नः। भुजो अर्थात् भुजो इति धातुनिर्देशः, धातोः कथनम् अस्ति।
भुजो कौटिल्ये इति खलु धातुः। ओदित अस्ति, ओकारस्य इति संज्ञा भवति भुज् त, तकारस्य नकारादेशः केन ओदितश्च इत्यनेन भुज् न व्याख्याता कथयति नत्वस्य सिद्धत्वात् जस्य पूर्वं कुत्वम्, एवं खलु। आदौ कुत्वं भवति, ततः नत्वं, नाम ततः अनन्तरं नत्वं भवति इति भावः। केन? चोः कुः इत्यनेन। सम्यक्। अग्रे किम् उदाहरणमस्ति पश्यामः। टु ओष्वी उच्छूनः इति कथयति, व्याख्याता कथयति उत्पूर्वात्, नाम उद् उपसर्गपूर्वकात् टु ओष्वी इति धातोः तत्र टु इत्येतस्यापि इति संज्ञा भवति, ओ इत्येतस्यापि इति संज्ञा भवति। टु ओष्वी इति धातोः क्तः, श्वी क्त कथयति यजादित्वात् सम्प्रसारणं पूर्वरूपं श्वीतो निष्ठायाम् इति नेट् हरिति दीर्घः निष्ठानत्वम्। अतः किं सिद्ध्यति? उच्छूनः, एवं खलु। श्वी इत्येतस्य कथं प्रक्रियां वदामः? श्वी ता सम्प्रसारणं, वकारस्य उसम्प्रसारणं, शु इ त पूर्वरूपं सम्प्रसारणाच्च, शु त श्वीतो निष्ठामिति इट् न भवति, हलः इति दीर्घः, शु त। सम्यक्। ततश्च प्रकृते उद् शून इत्यवस्थायां तद् शिवः इत्यत्र यथा प्रक्रिया तद्वदत्र प्रक्रिया षष्ठ्योटि इत्यादिना स्मर्तव्या। उच्छून विभक्तिकार्ये कृते उच्छूनः इति रूपं सिद्धं भवति। अन्यम् ओदितं धातुं गृह्णाति, मूले ओहाक् प्रहीण इति व्याख्याता घुमास्था इति ईत्वम् ईत्वम्, एवं खलु। हा त ओदितश्च इत्यनेन नत्वं, हा न घुमास्थागापाजा हाति सांहलि इत्यनेन ईत्वं, ही न प्रउपसर्गपूर्वकत्वात् प्रहीन, हीन इत्येतस्यापि ज्ञाता एव रूपसिद्धिः, उपसर्गः योजितः यदि तर्हि णत्वं भवति, तावदेव। व्याख्याता कथयति नत्वं कृत्यचः इति णत्वं, कृत्यचः इति सूत्रम् अस्माभिः पूर्वं पठितमेव, एवं खलु इति कश्चन विशेषः अत्र भवति। ततः अग्रे स्वादय ओदितः इत्युक्तं कथयति शूङ् प्राणि प्रसवे इत्यादयाः नवधातवः ओदितः इति दिवादिगणे उक्तमित्यर्थः, पठितमस्ति अस्माभिः। तत्र नाम यद्यपि तत्र ओकारः अनुबन्धत्वेन न दृश्यते, तथापि एतेन अतिदिश्यते ओदित्। सून इति कथयति शूङ् क्तः नत्वं शुकः इति निषेधः। क्तवतु पक्षे सूनवान्, यतः क्तवतु प्रत्ययोपि निष्ठासंज्ञक एव खलु, अतः ओदितश्च इत्यस्य प्रवृत्तिः क्तप्रत्ययपरतः अपि क्तवतु प्रत्ययपरतोऽपि, एवं खलु। दून इति व्याख्याते दूङ् परितापे अस्मात् क्तः स्वादित्वेन ओदित्वान्नत्वं दूनवान् क्तवतु प्रत्ययपक्षे च, एवं खलु। अग्रे कथयति व्याख्याता ननु डीङ् विहाय सा गतौ इत्यस्य उड्डीन इति कथन रूपं? कुतः? सेट्कत्वात् उगन्तत्वाभावेन शुकः किति इति निषेधस्य अप्रवृत्तेरित्यत आह। मूले पश्यन्तु, ओदिन् मध्ये डीङः पाठसामर्थ्यात् नेट्, एवं खलु। कथयति व्याख्याता इति सति निष्ठा तस्य ओदितः डीङः परत्वाभावात् नत्वस्य अप्रसक्तेस्तस्य ओदित्सु पाठो व्यर्थः स्यादित्यर्थः। कः अर्थः नाम
नाम डीङ् विहायसागतौ इति धातुः तत्र दिवादौ यः पठितः तस्य सेट्कत्वं वर्तते खलु। अतः इडाव्यवधानात् प्रकृते निष्ठातकारपरकत्वं डीङ् धातोः न खलु लभ्यते वा न वा। तत् स्पष्टमेव कथेन अस्ति व्याख्याता। पश्यन्तु, ननु डीङ् विहाय सा गतौ इत्यस्य उड्डीन् इति कथं रूपं सेट्कत्वात्, नाम सेट् अस्ति सः धातुः, सेट्कत्वात् उगन्तत्वाभावेन एषः धातुः उगन्तोऽपि नास्ति शुकः इति निषेधस्य अप्रवृत्तेः एवं खलु। अतः इटः निषेधोऽपि अत्र न प्रवर्तते एवं खलु। अतः इटाव्यवधानेन अस्य तकारस्य, नाम ओदित अस्ति अयं चेदपि, स्वादय ओदितः एतेन ओदित अस्ति अयं चेदपि, तर्हि अस्य नत्वमेव न प्राप्तं भवति। तर्हि स्वादिषु अस्य पाठः किमर्थः कर्तव्यः, नाम दिवादिगणे ये स्वादयः सन्ति, षु आदयः सन्ति ये, ते पाठः व्यर्थः खलु। इति चेत् व्यर्थः सन् अयं पाठः ज्ञापयति यद् अयं धातुः क्तप्रत्यये परतः अनिट् इति भावः। सम्यक्। अन्यत्र तु सेट् डैता डैतारु डैतारः इत्यादयः लुडादिषु डैष्यते इत्यादि लृटि च रूपाणि दृश्यन्ते, परन्तु क्तप्रत्ययपरतः अस्य अथवा निष्ठाप्रत्ययपरतः अस्य अनिट्त्वम् अवगन्तव्यम्, अनिट्कत्वम् अवगन्तव्यम् इति भावः। सम्यक्। तदेव व्याख्यातरा उक्तम्, इति सति निष्ठा तस्य ओदितः डीङः परत्वाभावान् नत्वस्य प्रसक्तेस्तस्य ओदित्सु पाठो व्यर्थः स्यात् इत्यर्थः। व्यर्थः सन् ज्ञापयति अयं धातुः निष्ठाप्रत्ययपरतः अनिट्। अतः अस्य ओदितश्च इत्यनेन निष्ठातकारस्य नत्वं भवत्येव इति भावः। उड्डीन, उद्डीन दकारस्य जष्टवेन डकारः भवति उड्डीनः इति तत्र प्रत्ययः भवति, क्तप्रत्ययः भवति। एवं खलु इति कश्चन अत्रत्यः विशेषः भवति। नाम कर्मणि अयं प्रत्ययः अवगन्तव्यः, यतः डीङ् इति धातुः अकर्मकः। कर्मण तर्हि अकर्मकश्चेत् नाम क्तप्रत्ययः भावकर्मणोः इत्युक्तं खलु, तर्हि तु भावे स्यात् खलु वा न वा। तर्हि उड्डीनः इति भावेपि पुंस्त्वम् अथवा कर्तरिक्तप्रत्ययः वा एषः। कर्तरिक्तप्रत्ययः यद्यपि पठनीयः अस्ति, अग्रे पठिष्यते। निष्ठाकर्मकश्लिशशीं स्थासवसदनरुहजीरितिभ्यश्च इति एकं सूत्रं, तादृशानि सूत्राणि अग्रे आगमिष्यन्ति, तानि विधानि आगमिष्यन्ति। इतोपि तर्हि स्पष्टी भविष्यति क्तप्रत्ययः क्व क्व भावकर्मणोः, क्व क्व कर्तरि। एतावता तु भावकर्मणोः एव इति मनसि स्थापनीयम् इति एतावान् विशेषः ओदितश्च इति सूत्रगतः भवति। इदानीं वयम् अग्रिमं सूत्रं पठामः। तत्र व्याख्याता इङ्गितं करोति द्रवमूर्ति इत्युक्त्वा। मूले पश्यामश्चेत् षष्ठम् इदं सूत्रं भवति। तत्र द्रवमूर्तिस्पर्शयोः स्यः इति अस्ति। तत्र षष्ठाध्यायस्य प्रथमपादस्य 24तमम् इदं सूत्रं भवति। निष्ठासम्बद्धः एव सम्प्रसारणविशेषः वर्तते। लक्ष्यं तु अस्ति शीनं घृतम् इति। अस्तु, द्रवमूर्तिस्पर्शयोः समीचीनं, सप्तमीविभक्तेः द्विवचनान्तं पदं भवति। स्यः इति पञ्चम्यन्तं पदं भवति। सम्यक्। तत्र
द्रवस्य मूर्तिः द्रवमूर्तिः द्रवमूर्तिश्च स्पर्शश्च द्रवमूर्तिस्पर्शौ तयोः द्रवमूर्तिस्पर्शयोः षष्ठी तत्पुरुषगर्भ इतरेतरयोगद्वन्द्वसमासः प्रकृते भवति। व्याख्याता कथयति श्यैङ्गतौ इत्यस्य कृतात्वस्य ष्य इति षष्ठी पञ्चमी नास्ति षष्ठी अस्ति। द्रवमूर्तिश्च स्पर्शश्च इति विग्रहः एवं खलु। तत्तु अस्माभिः पठितमेव, नाम विग्रहः कृतः एव, व्याख्यायामपि पठितः। अधुना कथयति मूर्तौ इत्यस्य विवरणं काठिन्यम् इति। मूले द्रवस्य मूर्तौ काठिन्ये नाम द्रवस्य मूर्तौ अर्थात् काठिन्ये नाम द्रवस्य काठिन्ये एवं खलु। अग्रे कथयति स्पर्शे चार्थे, मूले द्रष्टव्यं, स्पर्शे चार्थे शैङ्गस्सम्प्रसारणं स्यान्निष्ठायां। व्याख्याता सम्प्रसारणं स्यादिति शैङ्गस्सम्प्रसारणम् इत्यतस्तदनुवृत्तेरिति भावः। निष्ठायाम् इति कुतः? स्फायस्फी निष्ठायाम्। इतः पूर्वं स्तिः प्रपूर्वस्य इति भवति, ततोपि पूर्वं स्फायस्फी निष्ठायाम् इति भवति सूत्रम्। एवं खलु। अग्रे कथयति तथा च श्यैङ्गः क्ते आत्वे नाम श्यै क्त आत्वे एवं खलु। आत्वं केन कर्तव्यम्? आदे च उपदेशेषिति श्या त सम्प्रसारणे, सम्प्रसारणं केन कर्तव्यं? द्रवमूर्तिस्पर्शस्यः द्रवस्य काठिन्ये स्पर्शे च अर्थे खलु। अकारस्य इकारः सम्प्रसारणं पूर्वरूपे किं जायते? शि ता, तदेव कथयन्नस्ति व्याख्याता शित इति स्थिते। सम्यक्। इदानीं पूर्वं पठितेषु नत्वविधायकेषु सूत्रेषु केनापि अत्र नत्वं कर्तुं न शक्यते। तदर्थं प्रकृते अग्रिमं सूत्रम् अस्माभिः पठनीयं वर्तते। शीत इति अस्ति, तत्र शी इत्यस्य इकारस्य दीर्घः हलः इत्यनेन सूत्रेण अवगन्तव्यः। शीत नत्वार्थम् अग्रिमं सूत्रम् अधुना पठनीयम्। मूले व्याख्यायाञ्च सूत्रं दृश्यते, श्योस्पर्शे इत्यस्ति। तत्र श्यः इति पञ्चम्यन्तं, पञ्चमी विभक्तेः एकवचनान्तं, श्यै इत्येतस्य कृतात्वस्य पञ्चम्यन्तं। व्याख्याता कथयन्नपि अस्ति क्ष्यः अस्पर्शे इति छेदः, न स्पर्शः अस्पर्शः एवं खलु। कथयति दीर्घ इति मूले उक्तं खलु श्यैङः निष्ठा तस्य नः स्यात् स्पर्शे अर्थे एवं खलु। तत्र ओदितश्च अग्रे क्षियो दीर्घः, तदनन्तरं श्योस्पर्शे इति भवति। क्षियो दीर्घात् इति पूर्वमेव अस्माभिः पठितमासीत् एवं खलु। तर्हि अत्रापि नाम श्योस्पर्शे इत्यत्रापि रदाभ्यां निष्ठातो नः पूर्वस्य च इत्यतः निष्ठातः इति अनुवर्तते, नः इति च अनुवर्तते। अतः अयं सूत्रार्थः लभ्यते किं? श्यैङः निष्ठा तस्य नाम निष्ठायाः यः तकारः तस्य नः नकारः स्यात् अस्पर्शे अर्थे, स्पर्शार्थः तत्र न स्यात् धातोः इति भावः। कथयति नत्वात् प्रागेव हलः इति दीर्घ उचितं नाम शीता, नत्वात् पूर्वमेव। कुतः? नत्वस्य त्रैपादिकत्वात्। शीनं घृतम् उदाह्रियते, नत्वं जातं विभक्तिकार्यादिकं कृत्वा शीनम् इति रूपं च साधितम्। अग्रे कथयति घनीभूतमित्यर्थः। एतादृशः अर्थः कुतः?
यतः शैङ् धातोः तु काठिन्यार्थः नाम एतादृशार्थः कुतः इति चेत् अग्रे कथित धातूनामनेकार्थत्वात् धातूनामनेकार्थत्वम् इति प्रसिद्धः सिद्धान्तः खलु कथित यद्यपि घृते अपि अनुष्णस्पर्शोऽस्त्येव एवं खलु तथापि शीताख्यस्पर्शविशेषे एव विवक्षितः इति भावः नाम सामान्यस्पर्शेन शीताख्यस्पर्शविशेषे एव इदं नत्वम् इति भावः अन्यथा तु मूले तु साक्षात् उक्तमेव अस्ति खलु अस्पर्शे एवं खलु अग्रे उदाह्रियते अस्पर्शे किं शीतं जलं व्याख्याता कथयति अस्पर्शे किमिति शैङ्गः निष्ठा न तस्य नत्वं स्याद् इत्येतावदेव अस्तु इत्यर्थः नाम अस्पर्शे इति दलनिवेशः कुतः क्रियते शैङ्गः निष्ठा तस्य नत्वं स्यात् इत्येतावदेव अस्तु सूत्रार्थः अथवा सूत्रं स्याः तावदेव भवतु अस्पर्शे इति कुतः उच्यते तत्र शीतं जलम् इति प्रत्युदाहृतं कथयति शीतस्पर्शवदित्यर्थः अत्र कथयति द्रवमूर्ति इति सम्प्रसारणमेव द्रवमूर्तिस्पर्शयोः स्याः यतः स्पर्शे च अर्थे शैङ्गः सम्प्रसारणमित्युक्तं खलु कथयति न तु निष्ठानत्वमित्यर्थः निष्ठानत्वं तु न भवति यतः तत्र अस्पर्शे इत्युक्तम् एवञ्च कथयति द्रवमूर्तिस्पर्शयोः इत्यस्य स्पर्शे इदमुदाहरणं श्योस्पर्शे इत्यस्य तु प्रत्युदाहरणमिति बोध्यम् एवं खलु एकस्य सूत्रस्य कृते इदम् उदाहरणमस्ति अपरस्मै इदं प्रत्युदाहरणमस्ति इति भावः कथयति सूत्रयोः स्पर्शशब्दः प्रधानभूते गुणभूते च वर्तते तत्र गुणभूते विशेष्यनिघ्नः शीता आपः शीतं जलम् इत्यादि यदा तु स्पर्शविशेषः गुणः प्राधान्येन विवक्षितः तदा क्लीबत्वमेव शीतं गुण इत्यमरः एवं खलु इति कश्चन विशेषः अत्र उक्तः सैद्धान्तिकः अग्रे कथयति व्याख्याता सम्प्रसारणविधौ पृच्छति द्रवमूर्तिस्पर्शयोः किमिति मूले पृच्छन्नस्ति खलु द्रवमूर्तिस्पर्शयोः किं नाम द्रवमूर्तिस्पर्शयोः इत्येतस्य दलकृत्यं पृच्छन्नस्ति संश्यानो वृश्चिकः इति अस्ति अत्र काठिन्यार्थः अपि नास्ति स्पर्शार्थोऽपि नास्ति संश्यान इति कथयति अत्र स्पर्शस्य अप्रतीतेः न सम्प्रसारणं नत्वं तु भवत्येव इति भावः तर्हि संश्याक्त नत्वं भवति परन्तु सम्प्रसारणं न भवति यतः प्रकृते द्रवमूर्तिस्पर्शार्थः न गम्यमानः अस्ति इति भावः संश्यानो वृश्चिकः श्यै इत्येतस्य आत्मं तु भवत्येव परन्तु सम्प्रसारणं न भवति तावानेव विशेषः इति नाम संश्यानः वृश्चिकः इत्यनेन किम् अवगतं नाम शैत्यकारणात् गात्रसङ्कोचविशेषं प्राप्तवान् अस्ति यः वृश्चिकः अथवा कदाचित् प्रघातानन्तरं दशनानन्तरमपि शरीरस्य सङ्कोचविशेषम् एव कृत्वा तिष्ठति वृश्चिकः तादृशः अत्र अयं वृश्चिकः विवक्षितः वर्तते नाम अत्र तदेव द्रवमूर्तिस्पर्शार्थः नास्ति इति कृत्वा एव नत्वम् अपि न भवति इति भावः क्षन्तव्यः सम्प्रसारणं न भवति इति भावः नत्वं तु भवत्येव एवं खलु यथा अस्पर्शार्थः अत्र वर्तते इति कृत्वा इति एतावान् विशेषः अस्मिन् सूत्रे वर्तते अग्रिमं सूत्रमादाय अग्रिमे पाठे उपस्थिताः भविष्यामः अद्यतनपाठः तावत् अत्रैव उपसंह्रियते मङ्गलं कुर्मः श्रौत्रारहन्ति चणैर्गुण्यैर्महर्षिभिरहर्दिवन्तोष्टूयमानोऽप्यगुणो विभुर्विजयतेतरां पूर्वार्धे कथिता सूर्यपञ्चमाध्यायवर्तिनः
प्रत्यया अथ कथ्यन्ते तृतीयाध्यायगोचराः। एवञ्च पूर्वकृदन्तप्रकरणस्यास्य अस्माकं क्रमे विंश एष पाठः सम्पन्नताङ्गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवद्भ्यः।